ಮಹೋದಯೈಃ ಓದ್ಬಿಟ್ರೆ ಆಯ್ತದ, ಓದೋದಷ್ಟೆ. ರೈಟ್. ಏಷಾ ಮಂಗಳೂರು ಮಹಾನಗರೆ सेण्ट् अलोयशियस् महाविद्यालये संस्कृतप्राध्यापिका अस्ति. सा इदानीं प्रथम प्रयोगं चालयति. इदानीम् अत्र आत्मावलोकनमिति पत्रे 5 अङ्काः सन्ति. तत्र 0 तथा 5 अङ्काः न भविष्यति एव. कोऽपि परिपूर्णा नास्ति एव, न वा? शून्यमपि नास्ति. अन्यत्र अत्र अंशाः सन्ति. भवन्तमेव आत्मावलोकनं कुर्वन्तु, स्वस्वसामर्थ्यानुसारं तत्र अङ्कं ददातु. अस्तु. प्रथमतः आहारक्रमः अवगम्यते वा? अर्थ आಯ್ತಲ್ಲ ಎಲ್ಲರಿಗೆ? ಆತ್ಮಾವಲೋಕನಂ ನಿಮಗೆ ನೀವು ಸೆಲ್ಫ್ ಅಸೆಸ್ಮೆಂಟ್ ಇತಿ. सेल्फ असेसमेंट करते पञ्चाङ्काः न भवति, न सन्ति एव, परिपूर्णाः न स्मः. 0 न भवतु, शून्यं न भवतु, वयं सर्वे शून्याः न. अतः 4 अङ्क इत्युक्ते अत्युत्तम, उत्तमः, अत्युत्तमः. 3 अङ्क इत्युक्ते उत्तमः. अङ्कद्वयम् इत्युक्ते सामान्य, सामान्यः. 1 अङ्क इत्युक्ते नाट् आल् रैट्, नाट् साटिस्फैक्टरि. संस्कृते तृप्तिकरं न. एवमेव भवान् सर्वे चिन्तयित्वा झटिति मार्क् लेखनीयं. Those who did not get it may take it. ಅದು ಅವ್ರಿಗೆ ವೈದ್ಯರಿಗೆ ಕೊಟ್ಬಿಡೋದನ್ನ ಸುರೇಖಾ ವೈದ್ಯ ಮಾಸ್ಟರ್ಗೆ ಕೊಡು, ಅವ್ರು ಕೊಡ್ತಾರೆ. ಯಾರು ಬರಲಿಲ್ಲ ಅವರಿಗೆ. ಓಕೆ, ರೈಟ್, ಸ್ಟಾರ್ಟ್. ಇದು ಮಾಡ್ರಿ, ತೊಂದರೆ ಇಲ್ಲ. ಸ್ನೇಹ ಅಂತ ಕನ್ನಡದಲ್ಲಿ ಹೇಳ್ತೀವಲ್ಲ, ಸಂಸ್ಕೃತದಲ್ಲಿ ಸ್ನೇಹ ಅಂತ ಹೇಳಿದ್ರೆ ಆ ಅರ್ಥ ಕೊಡಲ್ಲ. ಹಾಗಾಗಿ ಮೈತ್ರಿ ಭಾವ, ಪ್ರೀತಿ ಅಲ್ಲ, ಮೈತ್ರಿ ಭಾವ. ಗೊತ್ತಾಯ್ತು. ಶೃಂಗಾರ ಹಾಸ್ಯ ಕರುಣಾದ್ಭುತ ಹಾಸ್ಯ ಭಯಾನಕ ಮಾಡಿದ್ದು ಶೃಂಗಾರ ಹಾಸ್ಯ. ತದ್ ಸ್ನೇಹ ಅಂತ ನೀವು ಕನ್ನಡದ್ದು ಮೀನಿಂಗ್ ತಗೊಂಡ್ರೆ ಫ್ರೆಂಡ್ಶಿಪ್ ಅಲ್ವಾ? ನಿಮ್ಗೆ ಅಭಿಲಕ್ಷಿತ ಯಾವುದು ಇಂಗ್ಲೀಷಲ್ಲಿ? ಫ್ರೆಂಡ್ಶಿಪ್. ಲವ್ ಅಂತಂದ್ರೆ ಮೈತ್ರಿ, ಮಿತ್ರತಾ, ಸೌಹಾರ್ದ ಅಥವಾ ಪ್ರೇಮ. ಪ್ರೇಮ. ಇದೆ ಪ್ರಾರಂಭಂ ಕುರ್ಮ. ಪ್ರಥಮ ಆಹಾರಕ್ರಮಃ. कदा आहारं स्वीकुर्मः वयं, कति, कथं, कीदृशः आहारः, सर्वं ज्ञात्वा अत्र अङ्कं दातव्यं. सेल्फ एनालैस् कृत्वा मम आहार पद्धत्यर्थम् अहं कति अङ्कान् ददामि इति अङ्कं यच्छन्तु. भवतां सिस्टम् सम्यक् अस्ति अथवा न इति. तत्र औट्पुट् इन्पुट् द्वयमपि आवश्यकम्. द्वितीयः मलशोधनं तथा जीर्णशक्तिः शीघ्रं करणीयं. तृतीयः शरीरसामर्थ्यं तथा क्षमता. तत्र नियमितव्यायामः, नित्यव्यायामः, योगाभ्यासः, ध्यानं, भ्रमणं सर्वम् अवगन्तुं शक्यते. मनोबलं, मनसः चाञ्चल्यम्, एकाग्रता. चतुर्थः तदनन्तरम् अस्माकं भावोद्वेगनियन्त्रणं, कोप, ताप, तुष्टि, आनन्द, भावोद्वेगाणां नियन्त्रणस्य सामर्थ्यं कथं भवति इति, कीदृशमस्ति इति. तदनन्तरम् अपजयनिर्वहणम्, असफलो भवामः चेत् कथं स्वीकुर्मः वयम् इति वक्तव्यं. तदनन्तरं कुशाग्रमतित्वं तथा सृजनशीलता. कुशाग्रमतित्वं, शार्प्नेस्, क्रियेटिविटी, तार्किकता तथा निश्चयात्मिका बुद्धिशक्तिः, निश्चयं कथं स्वीकुर्मः इति.
डिसिशन् मेकिङ्ग् तत्र द्वन्द्वातीतता स्वतन्त्रचिन्तनसामर्थ्यं श्रवण ग्रहण मनन स्मरण पुनर्वाचनशक्तिः तदनन्तरम् आत्मसाक्षिः तदर्थं ध्यान पूजा जप आस्तिकता अस्मासु अस्ति वा नास्ति इति तत्र ज्ञातव्यम् तदनन्तरं समाजे वयं कथं भवेमः इति भूतदया कारुण्यं निस्वार्थता त्यागबुद्धिः अन्यत् दक्षता इत्युक्ते कार्यसिद्धि समयप्रज्ञा समयपरिपालनम् अस्माकं यशसः सूत्रमिदम् इदानीम् आत्मावलोकनम् इदानीम् अवगन्तुं शक्यते खलु अस्तु कार्यानुसन्धानम् उत दीर्घसूत्रता इत्युक्ते कल करेंगे दीर्घसूत्रता तदनन्तरम् अस्मासु जीवनोत्साहः कथम् अस्ति इति जीवनोत्साहः नेतृत्वसामर्थ्यम् इनिशियेटिव् लीडर्शिप् नेतृत्वसामर्थ्यं नायकस्य लक्षणं तदनन्तरं सन्धि तथा दाक्षिण्यस्वभावः समझौता इति दाक्षिण्य समझौता संघर्ष तथा परिहारकौशलं यदि संघर्षः अस्ति चेत् परिहारस्य उपायाः वयं कथं दातुं शक्नुमः इति अन्त्यतः तत्र ज्ञानकौशलयोः योगदाने उदारता यदि आवश्यकं चेत् वयं दातुं शक्नुमः वा न इति अस्मासु तादृशी उदारता अस्ति वा नास्ति इति तत्र लेखनीयम् इदानीं किं कृतम् अस्माभिः आत्मावलोकनम् आहत्य टोटल करना है out of 100 how much you are getting come on संस्कृत कूडिसोलिके संकलयन्तु टोटल आहत्य कति अंकाः समभवन् हाँ अपने आप को कितना मार्क्स मिला खुद मूल्यांकन करके हो गया टोटलिंग हो गया हाँ अत्र टोटल 100 के ज्यादा those who have got more than 100 no why किमर्थम् इत्युक्ते मौल्याङ्कन विज्ञानस्य तत्त्वं एवं वर्तते out of 5 is the maximum कश्चित् वेदपण्डितः आसीत् बेङ्गलूरु संस्कृत महापाठशालायां ब्रिटिश कालानन्तरं परीक्षा सिस्टम् आगता तदा एकः वेदविद्वांसः कश्चित् विद्यार्थिनं प्रति वेद पठनं श्रुत्वा for him he gave out of 10 15 marks because he has repeated in such a beautiful way I have to give him more marks so assessment has a system and you are doing that right समीक्षा यदस्ति तस्य ಸೈಂಟಿಫಿಕ್ ವ್ಯವಸ್ಥಾ अस्ति ಆಯ್ತಾ ಟೋಟಲ್ ಆಯ್ತಾ ಇವಳಿಂದು ಬೆರಳಲ್ಲಿ ಎಣಿಸ್ತಾ ಇದ್ದಾಳೆ ಟಪ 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 ಪಾಪ ಆಗಲಿಲ್ಲ ಶಿಕ್ಷಕಸ್ಯ ಕೌಶಲಂ ನಾಮ झटिति कौण्ट् करणं एडिङ्ग् झटिति करणीयं मैथमेटिक्स् टीचर् तथा सर्वे एडिङ्ग् एव करणीयम् ओके ना नौ how many of you have got more than 90 plus 90 above 90 कति सन्ति कोई नास्ति above 80
kati santi? 80 and above. Those who have got more than 80 marks, oh, please stand up. I request you to stand up. Those who have got more than 80, please stand up. One more. Here one more. Hey, stand up. Evening and naach ke. Only one. Only one. How many have got more than 80? Only one. Now my question is, आपके लिए कुछ प्रश्न ये है, right? How is that? What is his name? नाम किम? Vishwanatha. How is that Vishwanatha has got so much of marks? Samskrite. Vishwanatha katham etavat ankan katham saha praptavan? How is that he has got more than 80 marks? It is only because the pen was in his hand, the paper was his own. Atma samiksha sadapi upari bhavet. समीचीनतया अस्माकं समीक्षा वयं न कुर्मः. किमर्थम् इत्युक्ते मम विषये अहमेव, if at all I love somebody, it is myself. Samskrite. If at all I love somebody in this world, it is myself. Jagati महता प्रीतिः कस्मिन् विषये वर्तते? मम विषये. अतः मार्क् हाकुवाग when you was marking, to whom I am marking? To myself, is it? Let me put more. So एवमेव भवतां समीक्षा उपरि भवेत्, उपरि जायेत, परन्तु तत् समीचीनम् अस्ति इति not guaranteed. Guarantee नास्ति. भवतु नाम. Those who have got more than 70, lift your hands. Those who have got more than 60, more than 50. Yes. Atmavalokam. Kimartham atmavalokam karaniyam? Chhatraha kakshayam tada kalabadhataya atmavalokanam kartavyam. Kimartham kartavyam atmavalokanam? को लाभः? आत्मावलोकनेन को लाभः? वदतु. एतत्तु कार्यागारं, भाषणं न. भाषणं पूरितं. वदतु. आत्मावलोकनस्य लाभः कः? अस्माकं दोषदर्शनं भवति, तथा अस्माकं शक्तिदर्शनमपि भवति. Strength and weakness. दोषदर्शनं कृत्वा, दोषानां दर्शनं कृत्वा किं करणीयं? दोषपरिहारः कथं करणीयं? गुणदर्शनात्. दोष अपोजिट् गुण. गुणदर्शनात् किं भवति? मम मनसि आत्मविश्वासः वर्धते. शिक्षकः छात्रान् आहूय, you are so good, don't worry, you will improve. तस्य आत्मविश्वासः अधिकं भवति. अतः आत्मविश्वासः तदा आत्मावलोकनं तदा करणीयः. एतत्तु प्रथम एक्टिविटी, प्रथम क्रिया. प्रश्नः अस्ति वा अस्मिन् विषये? Any questions about it? This is very necessary in the class because the student having come to the class in the beginning, first day, tasya manasi aham kaha भगवत्पादः शङ्कराचार्यः पृच्छति कोहम. कोहम इत्युक्ते कोहम, अहम एवम् अस्मि इति. भवतु. इसको कहते हैं एक्सटर्नल अप्राइजल. एतद् उच्यते एक्सटर्नल, सेल्फ अप्राइजल. एतत् स्वीकृत्य गृहं गच्छतु अथवा मित्रमेकं ददातु. मित्रः तव समीक्षां करोति. एतावत् अङ्कानि आगच्छति वा? न, एतावत् न भवति, एतावत् न भवति. यदि वयम् एतत् नीत्वा, यदि अहम् एतत् नीत्वा मम पत्नीं प्रति ददामि, सा दृष्ट्वा ददाति. अहं न पास् न भवामि. पास् एव न. तत्तु एक्स्टर्नल् अप्राइजल्. अन्येषां समीक्षा मम विषये. मम समीक्षा
मम पेन् द्वारा, मम समीक्षा अन्येषां द्वारा, एतयोर्मध्ये सत्यं कुत्र वर्तते? तत्र मध्ये वर्तते तत्र मध्ये वर्तते, न जाने। एवमेव जीवनपर्यन्तम् अस्माकम् अन्वेषणम् आत्मावलोकनं कृत्वा मम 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 सत्यस्थानं, my real ability, मम सत्य सामर्थ्यम् अन्वेषणीयं वर्तते। प्रश्नः अस्ति खलु वा? Any questions? No. Shall we go for the next exercise? एतत् सर्वं भवान् सर्वे शिक्षकः भूत्वा क्लास् मध्ये आरम्भे करणीयम्। ಏನು ಸರ್? इट्स् नेसेसरी अल्वा? अनेन छात्रः कक्षायाम् उपविश्य आत्मविश्वासेन शृणोति, अनन्तरं सः वर्धते। सेकेण्ड्, न, प्रतिदिनं मास्तु, मासे एकवारं भवतु। दोषनिष्कासनार्थं यदा भवान् स्नानादिकं कृत्वा प्राणायामं कृत्वा ध्याने उपविशति, ध्याने भगवतः आवाहनं तथा आत्मनः आवाहनं कृत्वा आत्मसमर्पणं कृत्वा भगवतः पुरतः, ओहो मम अन्तरङ्गे एतदस्ति मम दोषः, अद्य थोड़ा मैंने इसको निकाल करूँगा, एवमेव वयं प्रयत्नः करणीयम्। मासे एकवारं कर्तुम्। ओके, शैल वी गो फॉर द सेकंड एक्सरसाइज? ಇಲ್ಲ, ಅದಕ್ಕೆ ಚೂರು ಪ್ರಿಪೇರ್ ಆಗಬೇಕು, ಅದಕ್ಕೆ ಮೊದಲು एतत् सर्वम् एक्टिविटी ओरिएंटेड, राइट? क्लासरूम में ऐसा ही बैठने से बोर होता है, राइट? इसीलिए थोड़ा सा, in psychology we call it as defreezing. It's not freezing like this, defreezing. It is making the whole class flux. मम तावत् संस्कृत शब्द सम्पत् नास्ति, शब्द दारिद्र्यं वर्तते, इतः अतः अन्विषामि, मम मित्राणि सन्ति। इदानीं कार्यक्रमस्य आरम्भः झटिति वयं कुर्मः। ಈಗ ಇಬ್ಬಿಬ್ರು ಎದುರು ಮಾಡಿ ಕೂತ್ಕೊಳ್ಬೇಕು, ಸಂಸ್ಕೃತ ಹೇಳೋದು। परस्परम् इदानीम् अभिमुखं कृत्वा तत्रैव उपविशतु, अभिमुखं कृत्वा, जोड़ी, pair up and sit down in such a way that you face each other. Now, between the two, द्वयोर्मध्ये एकः, ए भवति, अन्यः बी भवति। एकः ए भवति, अन्यः बी भवति। Now, please lift your hands. A, all A's, lift your hands. A. Leave it. All B's, lift your hands. B. Okay, right. एतत् सर्वं संस्कृते वदनीयं, तादृशः रूढिः नास्ति, अतः मध्ये मध्ये इंग्लिश मिक्स करोमि। ओके, एक ए लिफ्ट योर हैंड्स, यस, ए, बी, यस, नाउ लिफ्ट, नाउ ए
प्रश्नमेकं पृच्छतु बी प्रति, बी उत्तरं ददाति, अनन्तरं तदेव प्रश्नं बी पृच्छति, ए उत्तरयति, चर्चा नास्ति, प्रश्न उत्तर सिंपली प्रश्न उत्तर। वदामि प्रश्नं वदामि प्रश्न एकम् इदु so प्रश्न ಒಂದು first question is why did you come here, भवान् अत्र किमर्थम् आगतवती अथवा आगतवान्। एकवाक्य उत्तरम्, ए पृच्छति बी उत्तरयति, अनन्तरं बी पृच्छति ए उत्तरयति। न लेखनीयं न, इदानीं केवलं जस्ट डिस्कसिंग, ओवर हो गया। ಇಲ್ಲ ಮತ್ತೆ yes, now the second question, what is the answer, वो क्या उत्तर दिया, किम तस्य, वो उत्तर क्या दिया, तस्य उत्तरं किमिति, अध्ययनार्थं, तस्य उत्तरं किमिति, भोजनार्थं, तस्य उत्तरं किमिति, शिक्षा शास्त्री भवितुं भवतु। नेक्स्ट, नाउ कक्षायां छात्राः, students will be more smart than you people, right? You should become more smart than the students. अतः झटिति ಈಗ ಜೋಡಿ ಚೇಂಜ್ ಮಾಡಬೇಕಂತೇನೋ ಯುಗಲ ಪರಿವರ್ತನ ಇತ್ಯುಕ್ತೆ fast, change your pair very fast, हो गया। कक्षायाम् एवं करणीयं, किमर्थम् इत्युक्ते छात्राः क्रियामिच्छन्ति, क्रिया सत्वे भवति करेक्ट, क्रिया सत्वे भवति। नाउ once again the first person will ask the question to the second and the second person will ask the question to the first in a clarified way. The question is, एतत्तु दिनत्रयस्य कार्यागारं, दिनत्रयमित्युक्ते दिवस 8 घंटे अಲ್ಲ ಸುಮ 24 hours ट्रेनिंग प्रोग्राम 8 घंटा प्रतिदिनं 24 hours ट्रेनिंग प्रोग्राम। मम जीवनस्य 24 hours वेस्ट न भवितव्यम्। अतः इदानीं प्रश्नः एवं वर्तते, व्हाट डू यू वांट टू लर्न इन दीस् 3 days? अस्मिन् कार्यागारे त्वं किं ज्ञातुम् अथवा को लाभः आवश्यकः, किं ज्ञातुम् इच्छति, कमान् प्रश्न, व्हाट डू यू वांट टू लर्न इन दीस् 3 days? ಇವರು कौशलानां विकासः नाम इदानीं कथं पाठनीयं, छात्राणां मनसि कथं सन्तोषः, कौशलानां विकासः अत्र भवतु इति। किं वदति भवान्, को लाभः अपेक्षितः? मम कर्तव्यनिर्वहणम्, इतोपि इतः गत्वा अहं शिक्षणं करिष्यामि, अतः तत्र शिक्षणस्य प्रभावी कर्तुम् उपायं चिन्तयामि। यदा अहं कक्षां गच्छामि तत्र उत्साहेन छात्राः शृण्वन्तु। ओके, भवान् किं वदति? कौशलानां विकासार्थं। कौशलानां विकासः, भवती किं वदति? कौशलानां विकासः। अधिकाधिकाः छात्राः अत्र
पाठनकौशलविषये उत्सुकाः सन्ति. महान् सन्तोषः, महान् सन्तोषः. So what was the question asked? प्रश्नः कः आसीत्? किं ज्ञातुमिच्छति? In English it is beautifully said as what do you want? What do you want from this program? संस्कृत भाषायां किमिच्छसि, किमिच्छसि अत्र कार्यशालायाम् अंत. Now the second question, once again very fast, change your pair, bega, fast, change your pair, bega, fast, change your pair, new pair, come on. हो गया. Now your new pair, the third and new pair has come. तृतीयो मित्रम, तृतीयं मित्रम अस्ति. इदानीं लास्ट क्वेश्चन, अंतिम प्रश्नः पृष्टव्यं. न यथास्थिति न भवतु. तत्रैव कुर्चिं परिवर्तयतु, तत्रैव चेर् परिवर्तयतु. न्यू पेयर. अनेन क्रमेण कक्षायां किं भवति? सर्वे छात्राः नूतनानि मित्राणि प्राप्नुवन्ति. हो गया? यस. नाउ द क्वेश्चन, थर्ड क्वेश्चन इज कम हियर. इट्स ऑल राइट, सिट डाउन. थर्ड क्वेश्चन इज, लास्ट क्वेश्चन इज, व्हाट वाज द सेकंड क्वेश्चन? सेकंड क्वेश्चन आसीत् किम अपेक्षितम. थर्ड क्वेश्चन इज what is that you don't want in these 3 days program? किम नेच्छसि अस्मिन् कार्यागारे एतत् न भवतु. पृच्छतु, मुक्ततया वदतु. This is what I don't want in this 3 days program. What is that? Yes. Tell me what you don't want. Sir, अस्मिन् कार्यागारे किं न स्यात्? यथा किम् इत्युक्ते त्रिदिनात्मकं खलु, त्रिदिनमेव बेस्ट न भवेत्. इत्युक्ते अस्माभिः यद् ज्ञातव्यं तदैव भवेत्. किं न भवतु अस्मिन् समयव्यर्थः न भवतु. वदतु. अस्मिन् कार्यागारे तृतीयदिवसीय कार्यशालायां समयव्यर्थः न भवति. समयस्य सदुपयोगः कथं भवेत्? समयस्य सदुपयोगः भवतु. बोर् न भवतु, बोरिंग लेक्चर्स न भवतु. मुक्ततया वक्तव्यं. बोरिंग लेक्चर न भवतु. तत्र भाषणं करोति, अत्र किं करोमि? निद्रां करोमि. एषः अत्र एवं न भवतु इति छात्राः मुक्ततया वदन्ति. ಇವರೆಲ್ಲ ಒಳ್ಳೆಯವರು, ಹಾಗೆಲ್ಲ ಮಾತಾಡುವುದಿಲ್ಲ ಮಕ್ಕಳು. They're all good people, therefore you are not speaking. Students will openly speak about this, then you will know what type of a student you have. Openly. So kakshayam chhatraah muktataya शिक्षकेन सह वक्तव्यम्. अतः एवमेव activities कृत्वा ते सर्वे स्नेहिताः, मित्राणि अथवा मैत्री भवतु. अधिकतया परं जानीमः. इदानीं भवन्तः सर्वे तत् कंप्लीट आत्मावलोकनं कंप्लीट कृतं किल? अस्माकं मनसि एवं वर्तते, अहं कीदृशः शिक्षकः भवामि, कीदृशी शिक्षकी भवामि इति. तथा भवितुं शिक्षकाणां मनसि किं किम् आवश्यकम् इत्यस्मिन् विषये अस्माकं रिसर्च वर्तते. We have our own research in how to make our children more powerful. कथम अस्माकं शिष्याणां, शिक्षकाणां, छात्राणां समर्थाः कथं करणीयम् इत्युक्ते शिक्षकाणां व्यक्तित्व विकास विषये we call it as human resource development, मानव संसाधन
विकास मानवसंसाधनविकासः कथं भवति इत्यस्मिन् विषये आधुनिके मैनेजमेंट साइंस मध्ये आधुनिके प्रबन्धनविज्ञानमध्ये कश्चित् विषयः अस्ति. दिस् इस् काल्ड् एस् ह्यूमन् रिसोर्स् डेवलप्मेण्ट्. अस्मिन् विषये मम तु पोस्ट डॉक्टरल रिसर्च अस्मिन् विषये I don't want to take more time. I would like to take only 20 minutes to present before you the crisp of human resource development, and this is put in as the syllabus for the third semester in MBA classes. You know MBA? MBA classes मध्ये third semester मध्ये एतदेव विषयं मया अस्माभिः कृतम्. अहमस्मि तस्मिन् विषये अस्मिन् विषये संस्कृतशिक्षकाः कथं एतद्विषयं कथं कक्षायां प्रयोजनीयम् उपयोग ಮಾಡಬೇಕಲ್ಲ उपयोग कथं कुर्युः अस्मिन् विषये अनन्तरं चिन्तयामः. इदानीं भवन्तः सर्वे एते कथमस्ति, स्मार्ट् स्टूडेण्ट्स् अस्ति वा? एते सर्वे स्मार्ट् स्टूडेण्ट्स् इति वा अथवा डल् स्टूडेण्ट्स् अस्ति वा? एकदम स्मार्ट नाम किं नाम? व्हाट इज स्मार्टनेस? We have a very smart student here. What is smartness? Learning something very fast in the right way, in the fastest way, right? So you will learn very fast within 20 minutes, something which I propose to give it for one semester for MBA students. You will learn it within. Is that okay? Therefore, I request all of you to turn your chairs and no space in the middle. Come as early as fast as possible to the nearest place. Hatra bani. Please come nearby. ಕಾಣ್ತದೆ ಎಲ್ರಿಗೆ? ಸ್ವಲ್ಪ ಮುಂದೆ ಬನ್ನಿ. ಈ ಕಡೆಗೆ ಬರ್ತೀರಾ? ಅದು ಶುರು ಮಾಡ್ತೇವೆ, ಸ್ಟಾರ್ಟ್ ಮಾಡ್ತೀವಿ. ಈಚೆ ಬರ್ತೀರಾ? ಅದನ್ನ ನೋಡ್ತಾರೆ ಎಲ್ರು. ಈಚೆ ಬರ್ತೀರಾ? ಬೋರ್ಡ್ ಬೇಕು. ಇಮೇಜಸ್ ಏನಾದ್ರು ಬಂದ್ರೆ ನೋಡ್ಬೇಕಷ್ಟೇ. ಈ ಟೆಕ್ಸ್ಟ್ ಅಂತ ಕರೆಕ್ಟ್ ಕಾಣಿಸುತ್ತೆ ನೋಡಿ, ಅವರೆಲ್ಲ ಅದನ್ನ ನೋಡ್ತಾರೆ. ನೀವು ಅಡ್ಡ ಆಗ್ಬಾರ್ದು ಅವರಿಗೆ. ವಿಡಿಯೋಸ್ ಹಾ, ಶುರು ಮಾಡುವ. एतत् सर्वम् आङ्ग्लभाषायाम् आसीत्. अहं तु देशे विदेशे एवमेव आङ्ग्लभाषा प्रेसेण्टेशन् कृतवान्. इदानीं डाक्टर् सुरेखायाः कृपया अद्य इदानीं संस्कृते अपि अस्ति. मानवसंसाधनाभिवृद्धि प्रस्तुति. मानवसंसाधनाभिवृद्धि, ह्यूमन् रिसोर्स् डेवलप्मेण्ट्. शिक्षा इत्युक्ते मानवसंसाधनस्य अभिवृद्धिः. यस् आर् नो? शिक्षा इत्युक्ते भगवता दत्तं भगवता दत्तस्य मानवसंसाधनस्य विकासः. अतः मानवसंसाधन विकासं, ह्यूमन् रिसोर्स् डेवलप्मेण्ट्. नेक्स्ट सृष्टिः मानवश्च, मैन् अमिड्स् क्रियेशन्. नेक्स्ट अस्माकं लोके, अस्मिन् लोके जडवस्तवः सन्ति. जड ಇವರೆಲ್ಲ ಬರ್ಕೊಳ್ಬೇಕಾಯ್ತಾ? ಬೇಡ ಅಂತ ಕಾಣುತ್ತಲ್ಲ, ಬರ್ಕೊಳ್ಳೋದು ಬೇಡ. ಲೇಖನೀಯಂ ನ ಭವಂತಃ ಸರ್ವೇ किमपि लेखनीयं न. यत् मुख्यतरम् अस्ति तत् मुद्रितं दीयते. शृणोतु. एतत् सर्वं तव शिरसि लेखनीयम्, अन्ते मनसि लेखनीयम्. If I allow the students to write down, they spend their time in writing, they don't listen, right? And if you don't write, you will be careful because that is important. It has to be carried on. Therefore, kakshayam notes, vina notes sarvam shrotavyam. Yat sthapyate shravanena tad sthapayatu. No chet gacchati. ಇದು ಕೇಳಿದರೆ ಇದು ಮುಖ್ಯ. ಕೇಳ್ತೇನೆ ಇದು ನಾನು ಮರಿಬಾರ್ದು ಅಂತಿದ್ರೆ ಚೆನ್ನಾಗಿ ಕೇಳ್ತಾರೆ. ಆದ್ದರಿಂದ ಕ್ಲಾಸ್ನಲ್ಲಿ ಬರ್ಕೊಳ್ಳೋಕೆ ಬಿಡದೆ ಅವರಿಗೆ ನಾವು ಇದು ಮಾಡಬೇಕು ಅನ್ನೋದು ಒಂದು ತಂತ್ರ. ಕಕ್ಷಾಯಾಂ ನೋಟ್ಸ್ ನ ದಾತವ್ಯಂ. ಯದಾ ಪಾಠ ಭವತಿ ತತ್ರ ತದಾ ತಸ್ಮಿನ್ ಸಮಯೇ ನೋಟ್ಸ್ ನ ಲೇಖನೀಯಂ ಇತ್ಯುಕ್ತೆ
छात्रः जागृतः भवति. किमर्थम् इत्युक्ते ಐ ಡೋಂಟ್ ವಾಂಟ್ ಟು ಮಿಸ್ ಇಟ್. ಹೇಳಿ ಹೇಗೆ ಹೇಳಬೇಕು ಅದಕ್ಕೆ? ಇದು ಒಂದು ದಿಸ್ ಇಸ್ ದಿ ಮೋಸ್ಟ್ ಮಾಡರ್ನ್ ಟೆಕ್ನಿಕ್ ಆಫ್ ಟೀಚಿಂಗ್. कक्षायां छात्राः ध्यानेन शृणुयुः चेत् नोट्स् न दातव्यं, छात्रैः न लेखनीयं च. शिक्षकैः नोट्स् न दातव्यं, छात्रैः नोट्स् न लेखनीयं. साक्षात् व्याख्यानं श्रोतव्यम्. अवधानं श्रवणे भवति चेत् स्मृतिः सम्यक् भवति, विस्मरणं न भवति. अस्माकं व्यापारः विभिन्नक्रियासु भवति चेत् प्रायः स्मृतिः सम्यक् न भवति. एतदपि टीचिंग टेक्निक् वर्तते. न किमपि लेखनीयम्, अनन्तरम् अहं पृच्छामि, त्वम् उत्तरं दातव्यम् इत्युक्ते स्मरणशक्तिः वर्धते. नो चेत् यदा लिखति सः ग्यारण्टी भवति, अत्र अस्ति किल, चिन्ता नास्ति इति. एवं न भवतु इति. जडवस्तवः सन्ति. जडवस्तूनां लक्षणं किम्? इनर्शिया लक्षणं किम्? by itself it doesn't do anything. Physics जडवस्तूनि स्वयं किमपि न कुर्वन्ति. Physics in 10th standard it is there. What is inertia? It is the state of an object which keeps on in the same state unless it is pulled by an external force. बाह्यशक्तिः न भवति. यावत् पर्यन्तं न प्रयुज्यते तावत् पर्यन्तं जडवस्तूनि स्थिररूपेण तथैव तिष्ठति. अस्माकं मध्ये अनेकाः जडपुरुषाः सन्ति, जडस्त्रियः अपि सन्ति. कक्षायां छात्राः एवं भवन्ति, जडवस्तवः सन्ति. द्वितीयं तु भगवतः सृष्टिमध्ये द्वितीयं तु जीवः, जीविनः, एते सर्वे प्लांट्स, पदार्थाः, वृक्षाः, सजीवाः, एते सर्वे प्लांट्स, सस्यानि सन्ति. तेषां सस्यानां मध्ये जीवः अस्ति वा न वा? जीवः अस्ति, परन्तु प्रज्ञा नास्ति. अतः यदि वयं वृक्षस्य कर्तनं कुर्मः, वृक्षः प्रतिक्रियां न ददाति. वृक्षः प्रतिक्रिया अಲ್ಲ ವಾಪಸ್ ಹೊಡೆಯುವುದಿಲ್ಲ, प्रतिताडनं न करोति, ಪ್ರತೀಕಾರಂ ನ ಕರೋತಿ. ರೈಟ್? अतः प्रज्ञा किमस्ति? प्रज्ञा डार्मेंट अस्ति. एजुकेशनल सैकालजी मध्ये एवं वदति, प्रज्ञा डार्मेंट अस्ति, सुप्त प्रज्ञा सुप्त अवस्थायाम् अस्ति. यारो जगदीश चंद्र बोस तस्य भारतस्य महान विज्ञानी. तस्य संशोधना एवं वर्तते, सस्येषु अपि संवेदनाः सन्ति. यदि प्रतिदिनं वृक्षस्य समीपे गत्वा एवं करोतु, तस्य वृक्षस्य फलः वर्धते इत्यपि तस्य संशोधनं वर्तते. सस्यानां मध्ये अपि प्रतिस्पन्दनं भवति इति अस्माकं वयम् अस्माकं सनातनधर्मे अपि एवमेव चिन्तयामः. एवमेव. ओके. तृतीयं ಬೇಗ ಮುಂದೆ ಎರಡನೇದು ಏನು ಓದಿಯೋದು? ಬುದ್ಧಿಮಾನ್ ಪ್ರಾಜ್ಞಃ ಶ್ವಾನಃ. श्वानः प्राणी, श्वानः बुद्धिमान प्राज्ञः, वो तो इंटेलिजेंट. ही इज इंटेलिजेंट. नाउ टेल मी, व्हाट इज द डिफरेंस बिटवीन यू एंड ए डॉग? भवतां तथा श्वान मध्ये, श्वान भवतयोः मध्ये, भवतयोर् मध्ये को विशेषः, को व्यत्यासः? व्हाट इज द डिफरेंस बिटवीन यू एंड ए डॉग? मनस्सु त्रियञ्च. श्वानस्य विचारशक्तिः नास्ति. अय्यो, एवमेव अस्य अज्ञानं. विचारशक्तिः अस्ति. प्रयोगः एवं कृतम्. एकं श्वानम् आनीय बिस्कत् दत्तं. तत् श्वानः बिस्कत् खादितं. द्वितीयं बिस्कत् दत्तं, श्वानं खादयति. अनन्तरं अंतरंगे स्थापितम् एकं दण्डं
दण्डं गृहीत्वा टाप् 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 ताडयति। 5 निमेषानन्तरं तत् सत्त्वा पुनरपि श्वानस्य समीपे गत्वा आगच्छ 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 बिस्कत् ददाति। सा आगच्छति वा? किं नागच्छति? स तु विचारयति, एषः आरम्भे बिस्कत् ददाति, अनन्तरम् अतः अस्य बिस्कत् अपि मास्तु, अस्य ताडनमपि मास्तु इति विचार्य निश्चयं करोति। बुद्धेः कार्यं किं? विचारणं निश्चयं करणीयम्। अतः you are wrong. Now tell me, what is the difference between you and a dog? वक्तुं पारयामः परन्तु एषः श्वानः वक्तुं न पारयति। वक्तुं न पारयति। पुत्री, एतदपि अलं, परन्तु श्वानाः यदि मिलन्ति ते परस्परं संवादं सम्भाषणं कुर्वन्ति। तेषां भाषा विभिन्ना, तव भाषा विभिन्ना। भवती तदीयां भाषां न जानाति। That's all. See, if the dogs join together, they speak in their own language. They speak in their own language. They have a language. Therefore, come and tell me. Bega. धर्मः नास्ति धर्म धर्म इत्युक्ते इंतो ಹೊಸದು ಹೇಳ್ತಾಳೆ ಇಂತ. What is this dharma? She says a new word. What is this dharma? Like this in the class, I come out. Like this in the class, you have to make natak करना है. नाटक करना. Dharma. I know it, but I don't. What is dharma? What is this dharma? क्षति रक्षितः। I don't understand so much of Sanskrit. Please tell me what is. यज्ञ अध्ययन दानानि तपः सत्यं her language is so high. I don't understand all this. Please speak to me in such a way that you speak to your son at maybe 5 years old. किं कर्तव्यं किं न कर्तव्यम् इति भावनः तस्य। एतत् धर्मं किल। श्वानं न जानाति वा? किं कर्तव्यं किं न कर्तव्यम् इति न जानाति वा? जानाति एव। So now the decision is there is no difference between the B.Ed students of this college and the dog. Is it? वदतु। मस्तिष्कस्य विकासस्य इत्युक्ते तव मस्तिष्कस्य विकासः जास्ति अधिकं किल? शारीरिकस्य विकासः, शरीरस्य विकासः, परन्तु मस्तिष्कस्य विकासः अधिकस्य मस्तिष्कस्य सामर्थ्यात् त्वं किं करोषि? खादनं, रोदनं, ध्यानशक्तिः, smelling shakti. He says that the dog is smarter because it's a smarana shakti. He is saying grana shakti is. Therefore what he says is dogs are stronger than me. So dogs are better than B.Ed students. Aina? एतत् सर्वम् एवमेव हास्यं कृत्वा कक्षायां चिन्तने छात्रान् नियोजनीयं। चिन्तने I am not better than any dog. Therefore, I should become something else. Now, the question is there. He is not getting the answer. Now, come to the third one. What is the next one? Come. Tritiya. Mundin chitra. 1 minute. What is that? अस्माकं मध्ये वर्तते राष्ट्र ऋषिः स्वामी विवेकानन्दः। तस्य साधना विषये वयं गर्वः, अस्माकं गर्वः वर्तते। साधकः वयं सर्वे विवेकानन्दवत् साधकः भवामः। एवमेव प्रेरयित्वा छात्राणां मध्ये त्वं जडः न, त्वं केवल बुद्धिमान् न, भगवतः निश्चयः एवं वर्तते। मानव शरीरं मानव जन्म कुतः मानव जन्म? साधनाय। यदि त्वं साधनां न करोति तर्हि तव जन्म व्यर्थ भवति। एवं मनसि आरम्भे एव कक्षायां विद्यार्थिनां मध्ये तेषां मनसि एवं कर्तुं शक्यते वा? टु मेक् अवर् स्टूडेंट्स हाइली मोटिवेटेड। या I should do something, so I should achieve something. Achievement oriented training program. एतदस्ति न्यू एजुकेशन पॉलिसी मध्ये
प्रमुखः अंशः अस्ति. एनी क्वेश्चन्स्? डू यू अंडर्स्टैंड? सो संस्कृतछात्राः अधिकाधिकतया अन्ये कुर्वन्ति वा न वा न जाने, संस्कृतछात्राः संस्कृतशिक्षकाः सर्वे कक्षायां मध्ये संस्कृतछात्राः भवन्तः सर्वे. अतः वयम् अन्येषाम् उपरि अधिकाधिकतया साधकाः भवामः इति प्रेरणा दातव्या. सರಿ सर, ಸ್ವಲ್ಪ ಬಿಡ್ತಾ ಇದ್ದೇನೆ, ಹೆಚ್ಚು ಕಡಿಮೆ ತೊಂದರೆ ಇಲ್ಲ. ಸಂಸ್ಕೃತ ಹೆಚ್ಚು ಕಡಿಮೆ ಅಡ್ಜಸ್ಟ್ ಮಾಡ್ತೀನಿ. ಎಸ್, ಓವರ್. ಪ್ರೇರಣಾ. ನೆಕ್ಸ್ಟ್ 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 ಸಮರ್ಥಃ ವ್ಯಕ್ತಿಃ ನಾಯಕಃ. ವನಮಧ್ಯೆ ಯಾರದು? ಸಿಂಹ ವನರಾಜ. ರೈಟ್, ವನರಾಜ. ರಾಜ ವನमध्ये. ಸಹ ಕಥಂ ರಾಜ ಅಭವತ್? ಸಿಂಹ ವನमध्ये ರಾಜ ಕಥಂ ಭವತಿ? ಸ್ವಶಕ್ತಿ कारणात्. ಶಕ್ತಿ कारणात् ಸಿಂಹಸ್ಯ ಮನಸಿ धैर्यः भवति, करेज् भवति. अतः यदा सिंहः वने गच्छति धैर्येण गाम्भीर्येण गच्छति, न श्वानवत् ಅಂತ ಹೆದರು ಹೋಗೋದಲ್ಲ. अस्माकं मध्ये सिंहसदृशाः सन्ति, श्वानसदृशाः अपि सन्ति अस्माकं मध्ये. एवं न? अस्माकं संस्कृतछात्राः किं भवितव्यं? श्वानसदृशाः भवितव्या, शृगालसदृशाः भवितव्यं न, वयं सर्वे सिंहसदृशाः भवितव्यम्. अतः अस्माकं पवर् शक्तिवर्धनं भवत्, करेज् वर्धनं भवत्. अनन्तरं वयं सर्वे मजेस्टिक् इत्युक्ते ಏನು ಸಿಂಹ गाम्भीर्यतया वयं जीवामः. नेक्स्ट इसको कहते हैं लीडर. एतद् उच्यते लीडर. नेक्स्ट त्वं नेक्स्ट बरली. देयर इज अ फन्नी स्टेटमेंट इन इंग्लिश. ಅದಲ್ಲ, ಅದು ಇದು ಇನ್ನೊಂದು ಬರಲಿಲ್ಲ ಪ್ರಾಣಿ. ಯಾಕೆ ಅದು ನೋಡು, ಇನ್ನೊಂದು ಪ್ರಾಣಿ ಬರಲ್ಲ. ಯೆಸ್, ವಿಲ್ ಫಿನಿಶ್ ಆಫ್. ಯೆಸ್, ದೇರ್ ಇಸ್ ಎನ್ ಇಂಗ್ಲಿಷ್ ಸ್ಟೇಟ್ಮೆಂಟ್. ಲುಕ್ ಎಟ್ ವಾಟ್ ಯು ವಾಂಟ್ ಟು ಬಿ than what you are now. That is Gardabha. वयं सर्वे किं भवितुम् इच्छामः? ततोप्यधिकतया मुख्यविषयः एवं वर्तते, त्वं किम् अस्ति इदानीं? तृतीया गर्भः. What do you want to be is important. Sir, what do you want to be is important. All of them have the great dream. I want to become that, this and that. More than that, God says, no, don't worry about what you want to be. Now think about what you are now. What is that? Gardabha. गार्धवस्य फर्स्ट पॉइंट क्या है? गार्धवस्य फर्स्ट पॉइंट किमस्ति? अलसः. गार्धवः किमर्थम् अलसः अस्ति? गार्धवः किमर्थम् अलसः अस्ति? मम कक्षायां कश्चित् विद्यार्थी अलसः अस्ति. B.Ed विद्यार्थी छात्राणां मध्ये अपि कश्चित् छात्रः अलसः. स्त्रीलिङ्ग एतत् अलसः, अलसी. अलसी. किमर्थं कश्चित् व्यक्तिः अलसः भवति? इंट्रेस्ट किमर्थं न भवति? इच्छा किमर्थं नास्ति? एवमेव गार्धवस्य उपरि आरोपः स्यात्. गार्धवः पृच्छति, ಏನಪ್ಪ, Oh, Mr. Gardava, what are you doing? The Gardava says, nothing. Now the next question is, you are doing nothing? Nothing. You are doing nothing? Third question again, the answer of the Gardava, why should I do something? Kimartham maya kartavyam. Maya kimartham kimapi kartavyam. Why should I do something? I am all right. I am quite happy. What is the problem with this ass, this donkey? क्या प्रॉब्लम क्या है? समस्या क्या है? समस्या कुतः? समस्या किमस्ति? गार्धवस्य मनसि किमपि साधयितुं लक्ष्यं नास्ति. अहं B.Ed
B.Ed पूरयित्वा अहं संस्कृतशिक्षकी भूत्वा ततः तस्मिन् कक्षायां तस्मिन् शालायां प्रिन्सिपाल् भूत्वा अहं एतत् सर्वं महत्वाकाङ्क्षा नास्ति, गर्दभस्य मनसि नास्ति, अतः अल्पतृप्तः एषः। अतः फर्स्ट वन इज लेजी, सेकंड वन इज हार्ड वर्क इन वेन। नामकर्ता क्यों किमर्थम तस्य परिश्रमः व्यर्थः कुतः? किमर्थं परिश्रमः व्यर्थः भवति? अस्माकं प्रयत्नः कदा व्यर्थः भवति? अय्यो, I read so much but I didn't get marks because the teacher is not good. एवं वा? एवं वा? एवं वा? न, व्यर्थ श्रमः कदा व्यर्थः भवति? Management, in the management science, it's a big question. Why do people fail? Even if doing hard work they fail. Why? किमर्थम् इत्युक्ते तेषां कार्यस्य पृष्ठतः पृष्ठभूमौ बुद्धिः नास्ति। लक्ष्य ಇದೆ, ಆದರೆ ಹಾರ್ಡ್ ವರ್ಕ್ ಹೇಗೆ ಮಾಡ್ತಾರೆ ಅಂದರೆ ಲೈಕ್ ಎ ಡಾಂಕಿ ಗರ್ದಭಸ್ಯ ಕಾರ್ಯಂ ಕುರ್ವನ್ನೇವ ಮಾಡ್ತಾ ಇರುವುದು ಕರ್ಣ ಪರಂತು ಫಲಂ ನಾಸ್ತಿ। किमर्थम् इत्युक्ते तस्मिन् कार्ये बुद्धियोगः न भवति। अतः बुद्धियोगेन यदि कार्यं क्रियते तत् हार्ड वर्क न भवति, तत् स्मार्ट वर्क न भवति। ओके, नेक्स्ट स्टूपिड इत्युक्ते भगिनी किमिति? मूर्खता। अस्य डेफिनिशन, व्हाट इज द डेफिनिशन ऑफ मूर्खता? अस्याः पुत्री एव अस्ति तत्र। ಎಂತ ಹೇಳಬೇಕಾ? So they doesn't listen to anything. Even if somebody tells anything, they are not ready to obey it. That's it. Even if she tells 100 times, she does the same thing once again. मूर्खः इत्युक्ते पुनरपि तदेव करोति, ज्ञात्वा तद् अविवेकम् अज्ञातम् इति तप्पु ಅಂತ ಹೇಳಿಕೆ तद् दोष, तदेव दोषं पुनरपि करोति। एतदेव मैनेजमेंट मध्ये स्टुपिडिटी मध्ये वयं we have done a lot of work in this research, right? So stupid people, Gardhava is stupid because it keeps on doing what it believes, doesn't change. People who do not change, we have a game for this. Parivartanam na bhavati. Yes. So अतः मूर्खस्य नास्ति औषधं। सिंहविषये काचित् सुभाषिता वर्तते। किं तत्? वदतु। नाभिषेको न संस्कारः। सर्वे वदन्तु, संस्कृत उच्चारणेन आरोग्यवृद्धिः जायते, हेल्तिಗೆ ಒಳ್ಳೆಯದು आरोग्यಕ್ಕೆ। न संस्कारः सिंहस्य क्रियते वने विक्रमार्जितसत्त्वस्य स्वयमेव मृगेन्द्रता। सिंहस्य कृते वनमध्ये ट्रैनिंग नास्ति। सिंहः कदापि सिंहासने उपविश्य इतः परम् अहं राजा एवं न भवति। तथापि स राजा विक्रमार्जितसत्त्व कारणात्। नेक्स्ट किमिदं? कस्तूरी मृगः सुगन्धमूलं नाभिमूले संस्थाप्य अत्र तत्र अटन्येव तिष्ठति, न जानाति कुत्र अस्ति सुगन्धमूलमिति। वयं सर्वे एवमेव ಅಂತರಂಗೆ ಜ್ಞಾನಮೂಲಂ ಸ್ಥಾಪಯಿತ್ವಾ ಅವಳು ಹೀಗೆ ಅವನು ಹೀಗೆ ಇಲ್ಲಿ ಹೀಗೆ ವಿ ಗೋ ಆನ್ ಸರ್ಚಿಂಗ್ ಫಾರ್ ನೀನು ಹೇಗೆ ನೋಡ್ಕೊಳ್ಳಲ್ಲ. ವಿ ಡೋಂಟ್ ಲುಕ್ ಇನ್ ಟು ಅವರ್ ಸೆಲ್ಸ್, ವಿ ಲುಕ್ ಔಟ್ಸೈಡ್ ಆ್ಯಂಡ್ ವೇಸ್ಟ್ ಅವರ್ ಲೈಫ್. therefore education is identifying the musk in ourselves. Identify the ज्ञान कुत्र अस्ति, ज्ञानं कुत्र अस्ति? अंतरंगे. अतः अंतरंग दर्शनेन वयं कस्तूरी मृगं जानीमः. कस्तूरी मृग musk deer searches far and wide for the source of scent, little realizing that the source of scent is within himself. अस्य संस्कृत रूपः कस्तूरी मृगः
सुगन्धमूलं स्वनाभिमूले संस्थाप्य सर्वत्र बहिरन्विषति नेतृत्वं नाम बलान्वेषणं तथा वर्धनम. This is the secret of Indian system of education. Social studies, science, mathematics, all deals with outside knowledge. But Samskrita deals with antaranga knowledge. How to manage my deha, my mind, my chitta, my atma. Things like this. Eta sarvam sanatana dharmasya. Munde. Next. Kasturi. Patatu. Kasturi kundal base. Mrig ढूंढे बनमाही. ऐसे राम घटी घटी. दुनिया देखे नाही. नाभिषेको न संस्कारः. Next. Okay. Now the question. Now there is an English question. The whole thing will go on in English. Okay? The whole thing will go on in English. Please stand up. You also please stand up. This is a question to all of you in the class. अस्मिन् कक्षायां सर्वेषां कृते क्वेश्चन परन्तु उत्तरं ददाति इंग्लिश भाषायामेव उत्तरं दातव्यं. किमर्थम् इत्युक्ते अहं संस्कृतं न जानामि. वदतु. How old are you? I am 22 years old. How old are you? I am 22 years old. How old are you? I am 23 years old. You ask the same question to me. Prichatu. Gatti keli. Uchchair prichatu. What is the question? Who told you that I am old? ये तत्तु संस्कृते कथं भवितव्यं न जानामि. Who told you I am old? I am 73 years young. She is 23 years old. ये 23 years का अज्जी लिखे ना, अज्जी लिखे ना, बुढ़ा. And here is an old man of 22 years. A joke like this in the class has a learning behind. अस्य हासस्य हासविषयस्य पृष्ठतः पाठः एवं वर्तते. अहं न कदापि ओल्ड इति चिन्तनीयम्. अहं कदापि ओल्ड इति चिन्तयेयम्. अहं सदापि यंग इति चिन्तयेयम्. अहं तु 73 years. मम पत्नी पुत्रः आमेले सोसे लिखेनु सोसे नुषा सर्वे पृच्छन्ति अयो किमर्थं गच्छसि भगवान सर्वं भगवान has given you everything, why do you go? I said I am young, therefore I go. There are many people who are 22 years old. I am 73 years young. अस्माकं छात्राः कक्षायां मध्ये यंग भवितव्यं, स्मार्ट भवितं. तदा छात्राः स्मार्टर भवन्ति, यंगर भवन्ति. अस्माकं कक्षा मध्ये महान् चेतनः विराजते. Correct? Question number 1. Question number 2. You get up. Next. मुक्सोदना. How do you spend your holiday? कथं तव holiday spend करोषि? विरामं कथं यापयति? अवकाशं कथं यापयति? मम अवकाशः मातुल गृहे. I spend my holidays in my enjoying ಮಾತುಲ ಗೃಹೆ. ಮಾವನ ಮನೆಗೆ ಹೋಗಿ ಕಾಲ ಕಳಿತೇನೆ. ಮದುವೆ ಆಗಿದೆ ಅವನಿಗೆ. ಮಾತುಲ ಅಂದ್ರೆ ಆಮ ಸೋದರ ಮಾವ ಮೇಲೆ ಹೆಂಡತಿ ಅಪ್ಪನ ಮನೆಯಲ್ಲ. Yes, you asked me the same question. I'm sorry, I don't have so much of time to spend. Therefore, I use my holidays by doing such program. I don't spend. Sit down. Now the question is spend and use. एते सर्वे वर्षद्वयपर्यन्तम् अत्र तिष्ठन्ति किल? अवश्यं. वर्षद्वयम् इत्युक्ते ओ महान् समयः. विरामेण वयं पठामः. एवं न. कालो गच्छति धीमताम्. Therefore, you have to go very fast. The time passes so fast. Therefore,
you have to use your time and get the best. Therefore, use my holidays by doing so many things. Next one is, last question is to all of you. Yasho rahasyam kim? Yasho rahasyam. What is the secret of success? Next one. Yasho rahasyam parishramah. Yasho rahasyah parishramah antala. Rahasyam parishramah. Next, English barli. Success depends upon hard work. Yes or no? There is an animal which works so hard, and that is donkey. Works so hard. Next one is, next. ಮುಂದೆ ಹೋಗು. ಯಶೋರಹಸ್ಯಂ ಕುಶಾಗ್ರತಾ ಪರಿಶ್ರಮಚ್ಚ. ಸ್ಮಾರ್ಟ್ ಅನ್ಲಿಕ್ಕೇನ್ರಿ ಸಂಸ್ಕೃತದಲ್ಲಿ? ಸ್ಮಾರ್ಟ್ ಸಂಸ್ಕೃತವೇ. ಸ್ಮಾರ್ಟ್ ಇತ್ಯಸ್ಯ ಶಬ್ದಸ್ಯ ಸಂಸ್ಕೃತ ರೂಪಂ ನ ಜಾನೆ. ಯಾರು? ಸುರೇಖಾ ರೈಟ್ಸ್ ಇಟ್ ಈಸ್ ಕುಶಾಗ್ರತಾ ಪರಿಶ್ರಮಶ್ಚ. ಕುಶಾಗ್ರತಾ ಗೊತ್ತಿಲ್ಲ. Sorry, anyway, success depends upon. Therefore, all my students become smart. Vayam sarve, asmakam chhatraah sarve kakshaya madhye smart bhavitavyam. Okay, next. Yogi bhavitavyam. Shikshakah yogi. ಅದೆಲ್ಲ ಸೇರಬೇಕು. ಸುಂದರ ಮತ್ತು ಹಾರ್ಡ್ ವರ್ಕ್, ಸ್ಮಾರ್ಟ್ ವರ್ಕ್ ಎಲ್ಲ ಬರಬೇಕು. ಬಿಡಿ, ನೋ ಪ್ರಾಬ್ಲಮ್. ಯಾಕೆ ಇಲ್ಲಿ ಯಾರು ಸ್ಮಾರ್ಟ್ ಇಲ್ಲ, ಇಲ್ಲಿ ಕಾಪಿ ಸ್ಮಾರ್ಟ್ ಸಿಗಲ್ಲ, ಸಂತಿಗಲ್ಲ. ಎಸ್, ಯೋಗಿ ಶಿಕ್ಷಕಃ. ಯೋಗಿ ಶಿಕ್ಷಕಃ. ಶಿಕ್ಷಕಃ ಯೋಗಿ ಭವಿತವ್ಯಂ. ಎಸ್ ಆರ್ ನೋ? किमर्थम् इत्युक्ते श्रीकृष्णः अर्जुनं प्रति वदति, तस्माद् योगी भवार्जुन. यदि त्वं योगी भवसि तर्हि सर्वेषां समस्यानां परिहारः जायते. सो योगी इत्युक्ते प्रथमतया अशुद्धिक्षयं, देह अशुद्धिः, डिटाक्सिफिकेशन् ऑफ द बॉडी, द माइंड एंड ऑल दैट. सो मनसि यद्वर्तते तत्सर्वं. ज्ञानदीप्तिः अशुद्धिक्षयः ज्ञानदीप्तिश्च. इदु पतञ्जलि योगशास्त्र ಅಂತ ಕಾಣ್ತದೆ. ದಟ್ ಈಸ್ ಶಿಕ್ಷಣಂ. सो अस्माकं कक्षायां छात्राणां मध्ये यत् प्राब्लम्स् सन्ति, अशुद्धि कारणात् प्राब्लम्स् सन्ति, अशुद्धि क्षयः भवतु, तथा शिक्षणं विराजते. शिक्षणं भवति. नेक्स्ट ज्ञानदीप्तिः भवति. नेक्स्ट ಮುಂದೆ ಹೋಗಿ ಬೇಗ, ವಾಕ್ ಫಾಸ್ಟ್. अतः योगशास्त्रे वदति निर्नाळग्रन्थयः युवजनानाम् अन्तरङ्गनिर्वहणम्. अन्तरङ्गे निर्नाळग्रन्थयः सन्ति, एड्रिनल् ग्लाण्ड्स् सन्ति. प्रथमग्रन्थिः एड्रिनल् ग्लाण्ड्. एड्रिनल् ग्रन्थि इफ् इट् डजन्ट् वर्क् प्रापर्लि, यदि न समीचीनतया कार्यं करोति एड्रिनल् ग्लाण्ड्, तर्हि भयः भवति, क्रोधः भवति. अतः थैमस् ग्लाण्ड् यदि समीचीनतया कार्यं न करोति तर्हि सङ्कुचितमनोभावः, स्वार्थः भवति. यदि पिट्युटरी ग्लाण्ड् समीचीनतया कार्यं न करोति, क्रौर्यः भवति, हिंसारतिः भवति, मारणं करोति. यदि पीनियल् ग्लाण्ड्, पीयूषग्रन्थिः समीचीनतया कार्यं न करोति तर्हि मनोविकारः भवति, लैङ्गिकप्रवृत्तिः जायते, अनन्तरं चपलता भवति. अतः अष्टवर्षे किं भवति? उपनयनं भवति. गर्भाष्टमे किं करोति? उपनयनं करोति. तर्हि तदनन्तरं मनोविकारः आरम्भः भवति. अतः 8 वर्ष अनन्तरं पूर्णतया डिसिप्लिन् रूपेण तर्हि शिक्षणं दातव्यम् इति. एकाग्रता न्यूनः भवति. नो अटेन्शन् स्पान् इन् दि क्लास्. न पृच्छति क्लास् कक्षायां. ही डजन्ट् लिसन् इन् दि क्लास् रूम्. नेक्स्ट वन, बेग निर्वहणोपायः किं करणीयम्? अतः सर्वे छात्राणां मध्ये एतत् चतुरुपायाः, चतुसूत्राणि. प्रथमतया सूर्यनमस्कारः प्रतिदिनं करणीयं. सर्वे छात्राः अत्र भवन्तः सर्वे कुर्वन्ति किल? टेल् मी, हाउ मेनी ऑफ यू आर डूइंग सूर्य नमस्कार एवरी डे? इफ यू आर not doing, you are not getting the blessing of Surya at all. To do Surya Namaskara, you have to get up earlier than Surya. What time does the Surya get up here in Hungary? 6 o'clock. Before 6 o'clock, you should be ready, do everything, and then look at Surya and do Surya Namaskara. And then Surya says, I bless you. Most of you are not getting the blessings of Surya Namaskara, because you are not doing Surya Namaskara. Surya Namaskaram na kritva Suryasya anugrahah na jayate. Next, pranayamah karaniyah pratidinam pranayamah karaniyah. अतः शाम्भवी मुद्रा, भ्रामरी च. भ्रामरी जानाति वा?
अस्माकं कर्नाटकराज्ये सर्वशिक्षा अभियानं गवर्नमेंट कर्नाटक मध्ये छात्राणां मध्ये लर्निंग डिसेबिलिटी किं करोति किं वदति लर्निंग डिसेबिलिटी हाँ तेषां छात्राणां मध्ये अस्माकं प्रयोगः प्रचलत् किं प्रचलत् कथं छात्रान् स्मार्ट करणीयं लर्निंग विषये ज़्यादा इंट्रेस्ट अधिक उत्साहः कथं वर्धनीयम् इत्यस्मिन् विषये अस्माकं निम्हान्स् द्वारा अस्माकं सर्वशिक्षा अभियाने अस्माकं प्रयत्नः कृतम् 2000 students we have worked on 2000 students selected 2000 students who are learning learning disabled we did them what was done every day in the morning for 20 minutes we were doing pranayama surya namaskara and for 12 minutes this one yadu so you after you become teachers bhavantah sarve shikshakaः bhavanti kila tavat युष्माकं कक्षा मध्ये अपि slow learners learning disability students will be there therefore how to improve them the best way is this one let us practice that now practice kurmah practice kurmah so namaskara beda अस्माकं diversion sensory organs divertory sensory organs diversion ಜಾಸ್ತಿ ಮಾಡುವ ಎರಡು ಆರ್ಗನ್ಸ್ ಏನು ಜ್ಞಾನೇಂದ್ರಿಯಾಣಿ ವೈವಿಧ್ಯಪೂರ್ಣಾನಿ ಜ್ಞಾನೇಂದ್ರಿಯಾಣಿ ದಾರಿ ತಪ್ಪಿಸುವ ಎರಡು ಇಂದ್ರಿಯಗಳು ಏನಂತಾರೆ ಪಥಭ್ರಷ್ಟಾನ್ ಕರ್ತುಂ for a student two indriyas trouble one is the eye the other one is the ear right see when he is studying he looks somewhere distraction when he is studying listen something distraction therefore the first thing that you have to do is ये दोनों को बंद करना है बंद करके इधर एक्टिविटी ज्यादा होने के लिए there is a sound called भ्रामरी that's called as इत्युक्ते इधर ओ इत्युक्ते इधर इत्युक्ते इधर इत्युक्ते ज्ञानचक्र मध्ये बुद्धि मध्ये विकासः जायते the vibration that is taken place in the brain particularly the right part of the brain which deals with feelings the left part of the brain which deals with thinking मस्तिष्कस्य दक्षिणभागः किं करोति भावना नियन्त्रणं करोति पश्चिमभागः किं करोति चिन्तनस्य अतः to make both of them balanced and to make active there is a beautiful system called as this now let us do it don't do it now with this you have to close the ear and with the other you close the ear and then take a long breath then at a high voice like a bee don't do it nobody will do it karna nahi if you do it you don't listen to me at all so high voice that is hennu dumbi anlike enantare स्त्री भ्रमरः यथा गायति उच्चैः गायति तथा एव गायनं करणीयम् This is a very dangerous and sensitive exercise. Yada vayam practice, when we are practicing all this, the psychology experts and Niemann's engineers, Niemann's psychology experts, they said, do it very, very carefully, not in a hurry. Therefore, you have to do it very slowly, right? Let us do it 3 times and sit back. And now we ask the question afterwards, how I am, how do I am? ನಾನು ಹೇಗಿದ್ದೇನೆ ಅಂತ ರೆಡಿ ಎಸ್ ಕ್ಲೋಸ್ ಯುವರ್ ಇಯರ್ಸ್ ಆ್ಯಂಡ್ ಕ್ಲೋಸ್ ಯುವರ್ ಐಸ್ ಸಿಟ್ ಸ್ಟ್ರೈಟ್ ಬ್ಯಾಕ್ ಬೋನ್ ಸ್ಟ್ರೈಟ್ ಎಸ್ ಇನ್ಹೇಲ್ ಟೇಕ್ ದಿ ಬ್ರೆತ್ ಇನ್ಸೈಡ್ ಇನ್ಹೇಲ್ ಶ್ವಾಸಂ ಸ್ವೀಕೃತ್ಯ ದೀರ್ಘತಯ ಕರಣೀಯಂ ಸ್ಟಾರ್ಟ್
द्वितीयवारं पुनरपि करोतु. Last time. Do it once again. Yes. Don't open your eyes. Sit comfortably. Hands down. Hasta down. Don't open your eyes. Don't open your eyes. You had a wonderful experience inside. Now go to your mind and ask your mind, Manaha kathamasti, Mama Priya Mitra, Mana, mind, how are you? Mama Priya Mitra, Buddhi, how are you? You are asking two questions, one to the mind, another to the intellect. Buddhim prati prashna, तथा मनः प्रति प्रश्न कथमस्ति कथमसि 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 how are you how are you how are you, and that will answer, I am quiet, I am comfortable, I am peaceful, I am happy. Okay, now open your eyes. छात्राणां मध्ये एवं प्रैक्टिकल ट्रेनिंग दातव्यम्. अतः तेषां मनसि अहमपि एवं कर्तुं शक्यते, एवं कृत्वा अहमपि मम वृद्धिः अपि जायत इति. ओके, नेक्स्ट बन्ता. सो कक्षायां मध्ये छात्रान् योग विश्राम क्रिया द्वारा उत्साहवर्धनं करणीयम्. एतत् सर्वं श्रुतं किल. इतः परं शृणोतु. कष्टाग्तदा? आयता? ओके, नेक्स्ट. Okay, next. Okay, over. Next. Go to the next one. Next. It's all over now. Yes. If there is any problem with any student, this way, yogic therapy is possible. Okay, next one is Karya Prashastyam, right? When you are doing a job, you have 4 choices. Number 1 is a thing which is important but not urgent. Second one is important and urgent. Third one is urgent but not important. Last one is neither urgent nor important. Karyanam vibhajanam evam karaniyam. ನಮ್ಮ ಮುಂದಿರುವ ಕೆಲಸಗಳದ್ದು ಅಂದಕ್ಕೇನು ಅಗ್ರಿಮ ಕಾರ್ಯಾನ್ ಏವಂ एतेषां कार्याणां मध्ये इम्पार्टेण्ट् बट् नाट् अर्जेण्ट् के सन्ति कानि सन्ति इम्पार्टेण्ट् एण्ड् अर्जेण्ट् कानि सन्ति ततः अर्जेण्ट् बट् नाट् इम्पार्टेण्ट् कानि सन्ति नैदर् इम्पार्टेण्ट् नार् अर्जेण्ट् एवं विभजनं करणीयं प्रथमम् इम्पार्टेण्ट् बट् नाट् अर्जेण्ट् परीक्षा सिद्धता इम्पार्टेण्ट् बट् नाट् अर्जेण्ट्. Thinking like this, if you postpone, you will have a problem. Second comes important and urgent. Next week is the examination, therefore studying is very important and urgent. Third one is urgent but not important. Coming to the college after finishing the breakfast. I have not taken the breakfast. I have to come to the college. Therefore, even if you don't eat a breakfast in the morning one day, you will not die. Therefore, it is, if you are eating urgently. Otherwise, don't eat, no problem. It is not important. Last one is TV serial, seeing television serials. Television serial alla nodu. I am a filmy man. I am connected with films. My filmy dunya mein hu. I am going to tell everybody that films are here only to, TV serials are here in this world, in this country, only to make money and to displease people and to defer people. Therefore, don't waste time by seeing TV. Don't waste time by seeing films. But you can see good films like me, my mind film like. At the free time, you can open your WhatsApp, YouTube. In the YouTube, if you can open and write there as film
Kurmavatara. The film where I acted was called Film Kurmavatara, for which we got so many awards, wherein I was the hero. He was hero actor, Mahatma Gandhi. Therefore, you can see that it has a lesson to teach you. So in the free time, it's 120 minutes film, 110 minutes film, you can see that. So good films and all that. So many people waste their time by seeing television, serials, and so it is neither important nor original. Mitrani, evameva karya prashastyam gnatva, karya vibhajanam karaniyam, karyam karaniyam iti. Next one. This part was taken by Stephen Covey from Kautilya's Arthashastra. I have picked up from that and then used it. Next one. Resources. There are resources in this world. Number one resource is Bhu Sampat. Second one is Khanija Sampat. Third one, Jala Sampat. Fourth one, Vayu Prakasha Sampat, air and light. Fifth one, Sasya Sampat. Sixth one, Prani Sampat. Nodidra illa? Look at the board. Over. Look at the board. Yes. Hey, tarpada. Nodiyate illa? Over. You got it? Improving memory power among students. Spanana Shakti Vardhanaya Evam Sarvam Karaniyam. Off madigida? Off madu. Yenu barbaradu. Kali barbeki. Yenu? Off madigida. Full one sari tegi. Barudilva? Ilva? Kashta agtada? Okay, now tell me, what is the first Sampat? Bhu Sampat? Khanija Sampat? Jala Sampat? Vayu Sampat? Sasya Sampat? Prani Sampat. Kakshayam, Vidyarthi, you have to make Vidyarthi tell it, repeat it. Samskrite etadapi adhikam. छात्राः तस्य आवृत्तिं कुर्युः Next. तथा कर्तव्यं यङ्कमपि विषयम् उक्त्वा आवृत्तिं यथा कुर्युः तथा कुर्युः. Next. There is one more Sampat other than this, and that is called Manava Sampat. Manava Sampat ityukte Chaturbhaga. Prathama bhagam to Deha Sampat, Dvitiyam to Manaha Sampat, Manas Sampat, Tritiyam to Buddhi Sampat. Barle. Physical, Sharirika Shakti, Bauddhika Shakti, Manasika Shakti, spiritual Shakti. All these four are to be coordinated to become Manava Sampat. Next, ಸ್ವಲ್ಪ fast ಹೋಗು. ಸ್ವಲ್ಪ ಬೇಗ ಹೋಗು, ಮುಂದೆ ಹೋಗು. Time ಓಡ್ತಾ ಇದೆ. Time ಇಲ್ಲ. And that is called as leader effectiveness. That's called as leader effectiveness. Netritva vikasaha. Kim karaniyam? Etesham sarvesham sampadam identify, mobilize, develop and manage. Samskrita identify, Anvisha, Parichayanam. Sureka Sikta. Parichayanam. Dvitiyam to ಇಲ್ಲಿ change ಮಾಡಬೇಡ ಈಗ ಟೈಮ್ ಇಲ್ಲ ಈಗ ಮಾಡಬೇಡ ನೀ ಸುಮ್ಮನಿರು ಅದನ್ನೇ ಹಾಕು ಸಾಕು Parichayanam. Dvitiyam to see you have to identify. As a teacher in the class, you have to identify the students. Here is a good student in music, here is a good student in grammar, here is a good student in kavya, like this. Identify, bring people together, develop and then manage. This is in management science we call it as leader effectiveness. Okay, next one. Munde. Okay, munde. What is leadership? Leadership mane prabhavaya, influencing. Prabhavaya. What is leadership? Ability to influence. Influence ekam vyaktim ganam tatha samagram samajam prabhavayitim yadi samarthosi tadeva tava netritvam. Next. Open-minded to listen and influence from youngsters. Kanishtanam madhye upavishya, students madhye upavishya, students listen from the students and develop. That is your leadership. There is many things that we learn from students and develop. The last one is manage yourselves. I should be able to manage myself through yoga. Next one. Munde hogi. So sources of influence. From where does a teacher get power? Number one is samskara, that is education training, shikshanam prashikshanam cha, sthana balam cha, jana balam cha, kula balam cha, avakasha sandarbhasya sadupayogena. Next hogu. Munde hogu. Okay, next. Secrets of success, very fast.
The first secret of a success, the first secret of success, यशो मूलं संस्कृत शिक्षकस्य प्रथमतया आकृतिः. यदि वयं कक्षां गच्छामः, मां दृष्ट्वा छात्राणां मनसि आहा आहा योग्यः शिक्षकः, योग्या शिक्षकी इति मनसि, our appearance, we should be able to present ourselves well in the class. Looking at me, he should get gaurava. He should be able to give gaurava. That is appearance. Second one is trait. मम स्वभावस्य नियन्त्रणं स्यात्. Next one is आसक्तिः. अभिरुचिः अनुगुण, अभिरुचिम् अनुसृत्य अस्माकं कार्यः करणीयं. Next skill, कौशलं. पुनरपि प्राक्टिस् कृत्वा स्किल् विषये परिणताः भवामः. नेक्स्ट कॉग्निशन, बुद्धिमान् भवामः. नेक्स्ट भावना. एतत् सर्वं, all the 6 are very important for a teacher. The next one is संदर्भस्य सदुपयोगः करणीयः. Next one ಮುಂದೆ ಹೋಗು. Okay, next one अनुभवः, experience. People learn by experience. अस्माकं कक्षायां अधिकतया प्रयोगः भवन्तु. अनेन प्रयोगेण सर्वे छात्राः अनुभवेन पाठं अवगच्छन्तु इति. अनुभवेन. vision and mission. Come on, tell me. भविष्यति किं भवितुमिच्छति? भवितुम् अस्माकं दृष्टिः कीदृशी भवतु, सृष्टिः किं भवतु इति. नेक्स्ट प्रिन्सिपल् इत्युक्ते I went to a shop. I went to a shop. अहम् आपणं गतवान्. तत्र there I asked him, get me a kg of sugar. अहं तं पृष्टवान् 1 किलो परिमितं शर्करां ददातु. सः he went inside and then came back and gave me a packet of sugar. सः अन्तः प्रविश्य पुनः प्रत्यागते 1 किलो परिमितस्य स्यूतस्य प्रदानं I कृतवान्. gave him 100 rupees. अहं तस्मै 100 रूप्यकाणि प्रादाम्. He gave me back 60 rupees. सः 60 रूप्यकाणि प्रत्यर्पितवान्. I was about to go, but I looked around. अहं गन्तुम् उद्युक्तः, किन्तु सर्वत्र दृष्टवान्. There was a board. The board तत्र एकं फलकमासीत्. Board said, honesty is the best policy. प्रामाणिकता उत्तमगुणः अस्ति इति तत्र लिखितमस्ति. There was a board. What is the board? Honesty is the best policy. And then I was about to go. अहं पुनः गन्तुम् उद्युक्तः. Tatra, I saw the merchant. He was smiling within. Inside he was smiling. अहम् आपणिकं दृष्टवान्, सः आभ्यन्तरे एव हसन् आसीत्. संशयः जातः. I started getting doubt. I called him, hey, come here, bring that balance. He brought the balance and I kept it on the balance. I kept the sugar on the balance, electronic balance. तुलाम् इलेक्ट्रानिक् तुलां आनयतु इति अहं तम् उक्तवान्. मम सन्देहः आसीत्. I kept this 1 kg of sugar and I found it was only 800 grams. अहं दृष्टवान् इलेक्ट्रानिक् तुला माध्यमेन केवलं 800 ग्राम्स् एव, 800 ग्राम् परिमितशर्करा. I was angry. अहं कोपाविष्टः अभवम्. I started saying, hey, you cheat. You say it is 1 kg. वञ्चकः अस्ति. It is only 800 grams. केवलं 800 And ग्राम्स् you are वर्तन्ते. putting a board that honesty is the best policy. किमर्थं तत्र तादृशफलकं स्थापितवान् प्रामाणिकता विषये? I threw it. अहं क्षिप्तवान्. I got back the money. अहं धनं प्रतिस्वीकृतवान्. Before going,
गमनात् पूर्वं asked him question. Are you not ashamed? Are you not ashamed? भवान् लज्जान्वितः नास्ति? Honesty is the best policy is the board. प्रामाणिकता उत्तमगुणः इति फलकं लिखितवान् अस्ति, लज्जा नास्ति? And you are doing this cheat. एवं वञ्चयितुम् उद्युक्तः भवान्? And with a smile he said, सः मन्दहासेन उक्तवान्, Sir, honesty is the best policy. महोदय प्रामाणिकता उत्तमगुणः अस्ति एव. Sir, honesty is the best policy. महोदय प्रामाणिकता उत्तमः गुणः अस्ति. Parantu, who told you that that is my policy? कः उक्तवान् तत्र विद्यमान तत्त्वं मदीयमस्ति इति? Then I said, Namaskar, went back, never went to his shop at all. अहं नमस्कारं कृत्वा ततः परं कदापि तत् आपणं न गतवान्. जानाति वा? So, प्रिन्सिपल् इत्युक्ते तत्त्वबद्धता इत्युक्ते अस्मिन् विषये अस्माकं बद्धता एवं भवितव्यम्. Honesty is the best policy is the board, but I do something else. The whole world, a large number of people in this country, in India, we are sorry, we are not tattva-baddha. We say something and we do something else. Samskrita shikshakaah na kadapi evam bhavitavyam. Alva sir? Samskrita shikshakaah yad vadami tadeva karomi. What I speak, what I talk, I walk. I talk, my walk. Right? मनस्येकं कर्मण्येकं. What is that? मनस्येकं वचस्येकं कर्मण्येकं महात्मनां. मनस्येकं कर्मण्येकं वचस्येकं दुरात्मनां. मनस्सिन्नत् वचस्सिन्नत् कर्मण्येकं दुरात्मनां. Yes. Tattva-baddhata, very important. If a teacher is tattva-baddha, very important. Next one. I want to get up early in the morning. अहं प्रातः शीघ्रम् उत्थातुम् इच्छामि. पञ्चवादने अलार्म् अपि अभूत्. तदा अहं I became awake. जागृतो अभवम्. अहं जागरितः अभवम्. तदा संघर्षः आरब्धः. मम देहः वदति माल्गो स्लिप डाउन. परंतु मम मनः वदति गेट अप यू हैव गॉट टू गो. संघर्षः मन देहयोर् मध्ये जातः. तदा बॉडी सेज स्लीप, द माइंड सेज गेट अप गो. Which party do you join? Body party or mind party? If you join body party, both of you together will sleep. If you join mind party, you get up, and that is manobala. It is willpower. एवमेव उदाहरणं दत्वा कक्षा मध्ये छात्राणां मध्ये when they get up early in the morning, प्रभाते I should not join body party, I should join mind party iti chintayitva saha thaitu will power. Next one is last one is कश्चित् गुरुः आसीत्. समीपस्थे उडुपी मध्ये शाला आसीत्. सः गुरुः he gave banana to everyone. एकस्मिन् एल्रिगू ಒಂದೊಂದು banana ಕೊಟ್ಟರು. He gave banana to each one and said eat this somewhere where there is nobody. तत्रत्यः गुरुः उडुपी मध्ये मठः अस्ति. तत्रत्यः गुरुः दत्तवान् कदलीफलानि प्रत्येकस्मै जनाय यत्र कोऽपि न भवति तत्र दत्त्वा खादत्. सर्वे खादित्वा आगतवान्. गुरुः पृच्छति त्वं कुत्र खादितवती? अहं मुस्कु हाकि अहं कम्बलम् आच्छाद्य यथा कोऽपि न पश्येत् तथा अहं खादित्वा आगतवान्. ನಾನು ಬಾಗಿಲಿಂದ ನಿಂತು ತಿಂದು ಬಂದೆ. अहं द्वारस्य पृष्ठभागे स्थित्वा खादितवान् इति अपरः उक्तवान्. ನಾನು ಬಚ್ಚಲ ಮನೆಯಲ್ಲಿ ತಿಂದು ಬಂದೆ. गृहं गत्वा खादितवान्, स्नानगृहं गत्वा खादितवान् इति अपरः उक्तवान्. ನಾನು ಅಲ್ಲಿ ತಿನ್ನಬಾರದು, ಅಲ್ಲಿ ತಿಂದು ಬಂದೆ. यत्र न खादनीयं तत्र गत्वा अहं खादित्वा आगतवान्.
परन्तु पञ्चमः आसीत् सः बाळेहण्णं यद् बनाना एवमेव एवमेव प्रत्यानीतवान् ಅವನು ತಿಂದಿಲ್ಲ ಹಾಗೆ ಇಟ್ಕೊಂಡಿದ್ದಾನೆ. अखादित्वा तथैव स्थापितवान् एकः पञ्चमः जनः. गुरुः पृच्छति त्वं कुतः न खादितवान्? सः वदति ನಿಮ್ಮ your condition was you have to eat where there is nobody. यत्र कोऽपि न भवति तत्र खादनीयमिति भवता सर्वत्र एकः अस्ति मां पश्यति एव स एव भगवान् अतः भगवान्. So the guru said all of you have failed, he is the only one who has passed. सर्वे पराजिताः. तस्य नाम कनकदास इति समीपस्थे उडुपि मध्ये तस्य चरित्र इतिहासः वर्तते. अस्माकं कक्षायां मध्ये छात्राणां मनसि एवं रूढनीयं न कोऽपि अस्ति अहं यत्किमपि करोमि न, सर्वत्र पश्यति भगवान्. आत्मसाक्षिरिति उच्यते, आत्मसाक्षिरिति उच्यते. फ्रेंड्स, लाइक दिस देयर आर 12 सीक्रेट्स ऑफ सक्सेस. 12 यशो मूलं वर्तते. If a teacher is good in all this, successful teacher. Therefore I will give you later the print of it. Next one. Next. Fast होगा इन्नु ಬೇಗ ಹೋಗುವ. डू इट. शक्तित्रयं वर्तते. प्रथमशक्तिः ज्ञानशक्तिः. अस्य ज्ञानस्य देवता का? शृङ्गेरी शारदाम्बा ज्ञानशक्तिः. द्वितीयः शक्तिः अस्ति इच्छाशक्तिः. इच्छाशक्त्याः देवी त्वं हि दुर्गा दशप्रहरणधारिणी. का एषा? दुर्गा देवी. और तृतीयं तु क्रियाशक्ति. मोर यू वर्क मोर यू गेट. What is that? Lakshmi. एतत् शक्तित्रयं मिलित्वा एव मानवसम्पदः भवति. सक्सेस् इस् बेस्ड् अपान् सामर्थ्यं. सामर्थ्यम् इत्युक्ते जन्मजातं प्लस् रूढितं. सृजनशीलता जन्मजातं रूढितं, परन्तु उपक्रमः इनिशियेटिव् अस्माभिरेव स्वीकर्तव्यम्. एतत् भगवान् न ददाति. नेक्स्ट. रूपत्रयं जनानां. देयर आर three type of people. First type of students in the class, kick start. They will start. ಸ್ವಲ್ಪ ಹೇಳಬೇಕು ಇಂಗ್ಲಿಷ್ ಸಂಸ್ಕೃತ ಹೇಳಬೇಕು. If you kick, then only they start. Otherwise केचन तादृशाः भवन्ति, किक् कुर्वन्ति चेदेव स्टार्ट् यथा यानं भवति तद्वद् भवन्ति. किक् द्वारा एव प्रहारेणैव प्रबोधिताः भवन्ति. पादप्रहारेण एव प्रबोधिताः. नो चेत् किमपि न कुर्वन्ति. ಈಗ ನಿಮ್ಮಲ್ಲಿ ಆ ಥರದವರು ಎಷ್ಟು ಜನ ಇದ್ದಾರೆ ಕೈ ಎತ್ತಿ. भवत्सु तादृशाः पादप्रहारेण ये जागरिताः भवन्ति, प्रबोधिताः भवन्ति, कति सन्ति? किक् स्टार्ಟ್ B.Ed छात्राः ಹಸ್ತಂ ಉಪರಿ ಕುರುವಂತು. ಇವಳಿದ್ದಾಳೆ ಒಬ್ಳು ಕಿಕ್ ಸ್ಟಾರ್ಟ್ ಅಂದ್ರೆ ಇವಳಿಗೆ ಒದ್ರೆ ಮಾತ್ರ ಕೆಲಸ ಮಾಡ್ತಾಳೆ, ಇಲ್ದಾರೆ ಹಾಗೆ ಕೂತಿರ್ತಾಳೆ. ಪಾದಾಘಾತೇನೈವ ಅಸ್ಯಾಹ ಸರಿ नाम्ना सा विजयिनी अस्ति. द्वितीयं तु प्रेरणा. करोतु इति पृष्ठतः. देयर इज अ ओल्ड बस. हाउ टू स्टार्ट द ओल्ड बस? धक्का देना पीछे. लाइक दैट a teacher or a parent धक्का माಡು. Listen, then they are all push models. They are called as push ಅಂದ್ರೆ प्रणोदनं नोदनं. प्रेरणं नोदनं. नोदनेनैव कार्यं कर्तुम् उद्युक्ताः भवन्ति. तृतीयो अस्ति किक बिना पुश बिना स्वयं कार्यं करोति. इसको कहते हैं सेल्फ स्टार्ट. वेयर आर यू? ओके. नेक्स्ट. सो अस्माकं छात्राणां मध्ये एबिलिटी वर्तते, मोटिवेशन वर्तते. मुंदे होगु. देयर इज एन इंग्लिश स्टेटमेंट. प्लीज रीड दैट. People are neither pulled from the front nor pushed from behind. They are driven from within. This is a English proverb. Samskrite karaniyam. People are neither pulled from the front. पुरस्ताद् आकृष्टाः न भवेयुः, पृष्ठतः प्रणुदिताश्च न भवेयुः. अन्तरङ्गस्य शक्त्येव स्वयं प्रवृत्ताः भवेयुः. अन्तरङ्गस्य ड्रैव् इत्युक्ते अन्तरङ्गस्य प्रेरणया एव यशः भवति. चालकेन ड्रैव् ಅಂತಃಶಕ್ತಿಯ एव प्रवर्तेरन्. नेक्स्ट मुदगि. सो ग्रुप् डिस्कशन् भवन्ति. सर्वे शिक्षकाः क्लास् मध्ये ग्रुप् कृत्वा प्रेरणीयं. नेक्स्ट अदರಲ್ಲಿ ಏನಾಗಬೇಕು? ನೆಕ್ಸ್ಟ್ ಐ ಶಾಲ್ ಸ್ಪೀಕ್ ಲೈಕ್ ದಿಸ್.
मया एव मुक्तव्यम् इति निश्चयं कृत्वा ग्रूप् मध्ये सम्भाषयति. नेक्स्ट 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 ग्रूप् डिस्कशन् मुन्दे होगी नेक्स्ट नेक्स्ट मुन्दे फीड्ब्याक् मौल्याङ्कनं भवति. एतत् सर्वं ಇದು ಬಹಳ ದೊಡ್ಡ ಟಾಪಿಕ್ ಆದ್ರಿಂದ ನಾನು ಫಾಸ್ಟ್ ಹೋಗ್ಬಿಡ್ತೇನೆ, ಟೈಮ್ ಇಲ್ಲ ಆದ್ರಿಂದ. ಮಧ್ಯಾಹ್ನ ಮೇಲೆ ಇದನ್ನು ತಕೊಂಡು ಮತ್ತೆ ಕಂಟಿನ್ಯೂ ಮಾಡಿ. ಇಲ್ಲ ಇಲ್ಲಿ ಮುಗಿತದೆ ಈಗ. ನಾವು ಮತ್ತಿಲ್ಲ ಮತ್ತೆ ಗೇಮ್ಸ್ ಅಂಡ್ ಆಕ್ಟಿವಿಟೀಸ್. ಐ ಹ್ಯಾವ್ ಗಾಟ್ 10 ಗೇಮ್ಸ್. ವೇರ್ ಡು ಐ ಡೂ? ನೆಕ್ಸ್ಟ್ ಮುಂದೆ ಹೋಗಿ ನೆಕ್ಸ್ಟ್ ಮುಂದೆ ಹೋಗಿ. सर्वे शिक्षकाः कक्षा मध्ये पब्लिक् स्पीकर् भवितव्यं. पब्लिक् स्पीकर् इत्युक्ते कक्षायां सार्वजनीन वक्तारः यथा भवन्ति तद्वत् भवेयुः सर्वेपि शिक्षकाः. सर्वे शिक्षकाः ಏನಂತಾರೆ ಪಬ್ಲಿಕ್ ಸ್ಪೀಕರ್ ಅಂತ ಕೇಳಿ ಸಾರ್ವಜನಿಕ ಕಕ್ಷಾ ಮಧ್ಯೆ. ಸೊ ಅದರಲ್ಲಿ ಫಸ್ಟ್ ಒನ್ ಪ್ರಿಪೇರ್. ವಾಟ್ ಇಸ್ ಇಟ್ ಕಾಲ್ಡ್? ಸಿದ್ಧತಾ, ಅದು ಪೂರ್ವ ಸಿದ್ಧತಾ. ವಿಷಯ ಸಂಗ್ರಹ ಭವಿತವ್ಯಂ, ಅನಂತರ ಎಡಿಟಿಂಗ್ ಭವಿತವ್ಯಂ, ಅನಂತರ ರೈಟಿಂಗ್ ಭವಿತವ್ಯಂ, ಕಾರ್ಡ್ मध्ये लेखनीयम्. ओके नेक्स्ट भाषणानन्तरं यदा भाषणं करोति तर्हि प्रथमं तु ಏನದು भङ्गिः इत्युक्ते posture. When you are speaking, how to stand? You should not stand like this, or you should not stand like this. Or when you are speaking, you should not stand like this. You should stand in such a way that everybody pleases. That is standing. ಮುಗಿತು another 5 minutes. Okay, next ಅಭಿನಯಃ. ಭಾಷಣ ಮಾಡುವಾಗ when you are doing speech, you should be able to give gestures. In the classroom it should also happen. Next one is eye contact. You should see everybody. सर्वेषां दर्शनं भवतु. अतः पास् मध्ये पास् करणीयं, यतिः भवतु. नेक्स्ट वन इज ಏನದು ಸ್ವರ. ಇಂಪಾರ್ಟೆಂಟ್ ವಿಷಯಸ್ಯ ಸಂದರ್ಭೆ ಪಂಚ್ दातव्यं. ಆಮೇಲೆ ಸ್ವರಸ್ಯ ಏನು ಹೇಳ್ತಾ ಅಲ್ಲಿಗೆ ವಾಯ್ಸ್ ಪಿಚ್. ನೆಕ್ಸ್ಟ್ उत्कृष्ट भाषणार्थं ಏನೇನು ಅವಶ್ಯಕಂ? ಪ್ರಾಸಬದ್ಧ ಪ್ರಶ್ನೆಗೆ ಪ್ರಹೇಲಿಕಾಃ ಸುಭಾಷಿತಾನಿ ಜೋಕ್ಸ್ ಇತ್ಯಾದಿ. ಓಕೆ ನೆಕ್ಸ್ಟ್ ಮುಂದೆ ಹೋಗೋಣ. ಫಾಸ್ಟ್ ಹೋಗ್ಬಿಡಿ ಮುಂದಕ್ಕೆ. Yes, ಮುಂದೆ ಹೋಗು. ಸೊ therefore ಅಂತೆ ಇಟ್ಸ್ ಓವರ್. ಗೆಟ್ ರೆಡಿ. Education and training is important, resulting in 2 things. One is व्यक्ति प्रभावः, विषय प्रभावः. इत्युक्ते कश्चित् डाक्टर् अस्ति, तस्य व्यक्ति प्रभावः. When you go there, speaks very well, but he is not a good doctor. Second one is, he is a good doctor, excellent doctor, but he doesn't speak well. Therefore, you have to develop both. Some teachers are very good, but not good teachers. Some good teachers are there, but not good. Both of you should develop. Okay, next is called Manava Samsadhanam. Next, human resources assess that. Heli, identify, mobilize, develop, and manage. This is called as. So, सर्वे छात्रा, सर्वे शिक्षकाः ವಿದ್ಯಾರ್ಥಿಗಳ ಮೇಲೆ ವಿದ್ಯಾರ್ಥಿನಾಂ ಉಪರಿ ರಿಸರ್ಚ್ ಕರಣೀಯಂ. ಸಂಧಾನಂ ಕುರ್ಯುಃ. ರಿಸರ್ಚ್ ಕರಣೀಯಂ. ಅನಂತರಂ ಮುಂದೆ ರಿಹ್ಯಾಬಿಲಿಟೇಟ್ ಕರಣೀಯಂ, ಕ್ಯೂರ್ ಕರಣೀಯಂ, ಡೆವಲಪ್ ಕರಣೀಯಂ. ನೆಕ್ಸ್ಟ್ ಮುಂದೆ ಹೋಗಿ. ನೆಕ್ಸ್ಟ್ ಪರಿಣಾಮಾತ್ किं भवितव्यं? फर्स्ट वन इज socialize the student. Next one is मनसः शिक्षणं and schooling the mind. Next, sharpening the intellect, and then self-regulating the emotions. This is the expected outcome of a student learning. When there is a student who is learning, you have to see that all the 4 things happen. Next one. So, संस्कृत शिक्षको भूत्वा भवतां पंथा शुभास्ते पंथानः सन्तु. श्री गुरुदेवेभ्यो नमः. How was the program? 1 minute. व्याख्यानं. Please sit for a while. 1 minute. निमेषद्वयं. 1 minute. Please sit down. 1 minute. See, all this is given as a subject in theory. Now in the afternoon, after bhojananantaram, vayam sarve ahatya naikaah kridaah. Many activities we have designed. That is our research. We have brought it all the way from Mangalore. Therefore, please come as early as possible after your food, so that we give you more and more games to play with children in this school. Thank you. ಬನ್ನಿ.
हरि ओम् इदानीम् अध्यक्षभाषणमस्ति श्रूयतां हरि ओम् अध्यक्षभाषणम् अल्पेषु क्षणेषु सम्पत्स्यते अनन्तरं झटिति अत्रैव वयं भोजनं करिष्यामः भोजनसम्बद्धते एका सूचना अस्ति सर्वैरपि स्थालिका आनेतव्या पुनश्च ये बाह्याः सन्ति छात्रावासे न वसन्ति तेषां कृते अत्र स्थालिकाः सन्ति इदानीम् अध्यक्षभाषणं चन्द्रकान्तभट्टवर्याणाम् अनन्तरं झटिति भोजनम् अत्रैव नमस्तुंग शिरश्चुंबी चंद्रचामरचारवे त्रैलोक्य नगरारंभ मूलस्तंभाय शंभवे इदानीं भवद्भिः अत्र साक्षात्कृतमस्ति यत् श्लिष्टा क्रिया कस्यचित् आत्मसंस्था संक्रांतिरन्यस्य विशेषयुक्ता यस्योभयं साधु सशिक्षकाणां धुरि प्रतिष्ठापयितव्य एव इत्युक्ते शिकारीपुर कृष्णमूर्ति वर्याः शिखरे स्थापनीयाः कुत्र शिखरे अध्यापकानां शिखरे कथम् इति चेत् तेषां संक्रमण सामर्थ्यं ज्ञानस्य संक्रमण सामर्थ्यम् अनितर साधारणं वर्वर्ति वयम् इदानीम् अत्र साक्षात् कृतवन्तः यत् ते कथं भवतः सर्वान् तथैव भवतां सर्वेषां मस्तिष्कान् ते हिप्नोटैस् कृतवन्तः यथा ते वदन्ति तथा भवन्तः कुर्वन्तः आसन् अहं पश्यन् अस्मि भवतां स्व अस्तित्वम् एव भवन्तः समर्पितवन्तः कारणं किं शिष्यचित्तापहारकः भवतां सर्वेषां चित्तस्य अपहरणं कृत्वा ते पाठितवन्तः दैट इज व्हाई he became a famous and active and very good teacher अतः तेषां पाठनेन भवन्तः सर्वेपि उपकृताः सन्ति भवन्तः अपि अग्रिमजीवने क्रियाशील शिक्षकाः शिक्षिकाः भवेयुः यथा क्रिया केवलमुत्तरं मया आरम्भे उक्तं किल क्रिया केवलमुत्तरम् अतः सक्रियाः भूत्वा भवन्तः कार्यं कृत्वा शिक्षकाः भूत्वा जीवने सफलाः भवन्तु सद्यकाले अहम् एतादृश विशिष्ट एक्टिव सेशन सक्रिय सत्रं चालितवन्तः अतः तेभ्यः भवतां सर्वेषां पक्षतः कार्तज्ञं विनिवेद्य अध्यक्षभाषणं समापयामि धन्यवादः आध्यक्षवचोभिः अस्मान् तोषितवन्तः प्रोफेसर चन्द्रकान्तभट्टवर्याः तेभ्यः सान्दर्भिकधन्यवादाः एवं व्याख्यानं कृतवद्भ्यः एक्टिविटी बेस्ड टीचिंग संदर्भे भवतः सर्वान् जागरितवद्भ्यः शिकारीपुर कृष्णमूर्तिवर्येभ्यश्च धन्यवादाः पुनः एकवारं सूचना अस्ति बालिकाः स्वप्रकोष्ठं गत्वा स्थालिकाः आनयन्तु अत्रैव भोजनात् परं कुत्रचित् स्थापयन्तु भोजनात् परं स्थालिकाः स्थापयन्तु कुत्रचित् अनन्तरं झटिति भोजनोत्तरं सत्रम् आरप्स्यते बोरिंग न भविष्यति क्रीडामाध्यमेन सत्रं भविष्यति अतः सपादद्विवादने